अथ प्रथमाष्टके पञ्चमप्रश्नप्रारम्भः। ॐ अग्नेः कृत्तिकाः शुक्रं परस्ताज्ज्योतिरवस्तात् प्रजापतेरोहिणी आपः परस्तादोषधयोऽवस्तात् सोमस्येन्वकाविततानि परस्ताद्वयन्तोऽवस्तात् रुद्रस्य बाहू मृगयवः परस्ताद्विक्षारोऽवस्तात् आदित्ये पुनर्वसु वातः परस्तादार्द्रभवस्तात् बृहस्पतेः स्तिष्यः जुह्वतः परस्ताद्यजमाना अवस्तात् सर्पानाभाश्रेषाः अभ्यागच्छन्तः परस्तादभ्यानृत्यन्तोऽवस्तात् पितॄणां मघाः रुदन्तः परस्तादपभ्रगुंशोऽवस्तात् रियं नः पूर्वे फल्गुनी जाया परस्तादृषभोऽवस्तात् भगस्योत्तरे वहतवः परस्ताद्वहबाना अवस्तात् देवस्य सवितुर्हस्तः पृथवः परस्तात् सडिरवस्तात् इन्द्रस्य चित्रा ऋतं परस्तात् सत्यभवस्तात् वायोर्निष्ट्याः व्रततिः परस्तादसिद्धिरवस्तात् इन्द्राग्निगोर्विशाखे युगानि परस्तात् कृशमाना अवस्तात् मित्रस्यानुराधाः अभ्यारोहत्परस्तादभ्यारूढमवस्तात् इन्द्रस्य रोहिणी शृणत्परस्तात् प्रतिशृणदवस्तात् निरृत्यै मूढवर्हणि प्रतिभञ्जन्तः परस्तात् प्रतिशृणन्तोऽवस्तात् अपां पूर्वा अषाढाः वर्चः परस्तात् सवितिरवस्तात् विश्वेषान् देवानामुत्तराः अभिजयत्परस्तादभिजितमवस्तात् विष्णोः श्रोणापृच्छमानाः परस्तात् पन्था अवस्तात् वसो नागश्रविष्ठाः भूतं परस्तात् भूतिरवस्तात् इन्द्रस्य शतभिषक् विश्वव्यचाः परस्तात् विश्वक्षितिरवस्तात् अजस्यैकपदः पूर्वे प्रोष्ठपदाः वैश्वानरं परस्तात् वैश्वावसभवस्तात् अहेर्बुध्निगस्योत्तरे अभिषिञ्चन्तः परस्तादभिषुण्वन्तोऽवस्तात् पूष्णो रेवती गावः परस्तात् वत्सा अवस्तात् अश्विनोरश्वयुजौ ग्रामः परस्तात् सेढावस्तात् यमस्यापभरणीः अपकर्षन्तः परस्तादपवहन्तोऽवस्तात् पूर्णपश्चाद्यत्ते देवा अदधुः यत्पुण्यन्नक्षत्रं तद्भट्कुर्वीदोपव्युषं यदा वै सूर्य उदेति अथ नक्षत्रं नैति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावति कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते एवं हवै यज्ञेषुञ्च शतद्युं तञ्च पात्स्यो निरवसाययाञ्चकार यो वै नक्षत्रियं प्रजापतिं वेद उभघोरेन् लोकयोर्विदुः हस्त एवास्य हस्तः चित्राशिरः निष्ट्या हृदयम् ऊरू विशाखे प्रतिष्ठानुराधाः एष वै नक्षत्रिकः प्रजापतिः य एवं वेद उभघोरेण लोकयोर्विदुः अस्मिग्गश्चामुष्मिग्गश्च यां कामके ततु हितरं प्रिया स्यादिति तान्निष्ट्यायान् दद्यात् प्रियैव भवति नेवतु पुनरागच्छति अभिजिन्नाभनक्षत्रम् उपरिष्टादषाढाणाम् अवस्तात् श्रोणायै देवासुरास्तिङ्गत्ता आसन् ते देवास्तस्मिन्नक्षत्रेऽभ्यजगन् यदभ्यजगन् तदभिजितोऽभिजित्वं यं कामकेतानपचीयञ्जगेदिति तमेतस्मिन्नक्षत्रे यातकेते अनपचीयमेव जगति पापपराजितमिभतु प्रजापतिः पशून सृजत ते नक्षत्रं नक्षत्रमुपातिष्ठन्त ते समावन्त एवाभवन् ते रेवतीमुपातिष्ठन्त ते रेवत्यां प्राभवन् तस्माद्रेवत्याः पशूनां कुर्वीत यत्किञ्चाहार्वाचीनगुं सोभात् प्रैव भवन्ति
सलिलं वा इदमन्तरासीत् यदतरन् तत्तारकानान्तारकत्वं यो वा इह यजते अमुगुंसलोकन्नक्षते तन्नक्षत्राणान्नक्षत्रत्वं देवगृहा वै नक्षत्राणि य एवं वेद गृह्येव भवति यानि वा इमानि पृथिव्याश्चित्राणि तानि नक्षत्राणि तस्मादश्लीलनामग्श्चित्रे नावस्येन्न गजेत यथा पापाहे कुरुते तादृके वदते देवनक्षत्राणि वा अन्यानि यवनक्षत्राण्यन्यानि कृत्तिकाः प्रथमं विशाखे उत्तमं तानि देवनक्षत्राणि अनुराधाः प्रथमम् अपभरणीरुत्तमं तानि यवनक्षत्राणि यानि देवनक्षत्राणि तानि दक्षिणेन परिगन्ति यानि यवनक्षत्राणि तान्युत्तरेण अन्वेषावरात् स्मेति तदनुराधाः ज्येष्ठमेषामवधिष्मेति तज्ज्येष्ठघ्नी मूलमेषाववृक्षामेति तन्मूलवर्हणि यन्नासहन्त ततषाढाः यदश्लोनते तच्छ्रोणा यदशृणोत् तच्छ्रविष्ठाः यच्छतमभिषज्यन् तच्छतभिषक् प्रोष्ठपदेषूदगच्छन्त रेवत्यामरवन्त अश्वयुजोरियुञ्जत अपभरणीष्वपावहन् तानि वा एतानि यवनक्षत्राणि यान्येव देवनक्षत्राणि तेषु कुर्वीत यत्कारी स्यात् पुण्याः एव कुरुते देवस्य सवितुः प्रातः पृथवः प्राणः वरुणस्य सायमासवोपानः यत्प्रतीचीनं प्रातस्तनाहात् प्राचीनगुं सङ्गवात् ततो देव अग्निष्टोमन्निरमिमत तत्तदात्तवीर्यन्निर्मार्गः मित्रस्य सङ्गवः तत्पुण्यन्तेजस्व्यः तस्मात्तर्हि पशवः समागन्ति यत्प्रतीचीनगुं सङ्गवात् प्राचीनं बध्यन्दिनात् ततो देव उक्थ्यन्निरभिमत तत्तदात्तवीर्यन्निर्मार्गः बृहस्पतेर्मध्यन्दिनः तत्पुण्यन्तेजस्व्यः तस्मात्तर्हि तेक्ष्निष्ठन्तपति यत्प्रतीचीनं मध्यन्दिनात् प्राचीनमपराह्नात् ततो देवाः षोडशिनन्निरभिमत तत्तदात्तवीर्यन्निर्मार्गः भगस्यापराह्नः तत्पुण्यन्तेजस्व्यः तस्मादपराह्ने कुमार्यो भगमिच्छमानाश्चरन्ति यत्प्रतीचीनमपराह्नात् प्राचीनगुं सायात् ततो देवा अतिरात्रन्निरभिमत तत्तदात्तवीर्यन्निर्मार्गः वरुणस्य सायं तत्पुण्यन्तेजस्व्यः तस्मात्तर्हि नानृतं वदेत् ब्राह्मणो वा अष्टाविगुंशो नक्षत्राणां समानस्यान्नः पञ्चपुण्यानि नक्षत्राणि चत्वार्यश्लीलानि तानि नव यच्च परस्तान्नक्षत्राणां यच्चावस्तात् तान्येकादश ब्राह्मणो द्वादशः य एवं विद्वान् संवत्सरं व्रतं चरति संवत्सरेणैवास्य व्रतं गुप्तं भवति समानस्यान्नः पञ्चपुण्यानि नक्षत्राणि चत्वार्यश्लीलानि तानि नव आग्नेयीरात्रिः ऐन्द्रमहः तान्येकादश आदित्यो द्वादशः य एवं विद्वान् संवत्सरं व्रतं चरति संवत्सरेणैवास्य व्रतं गुप्तं भवति ब्रह्मवादिनो वदन्ति कति पात्राणि यज्ञं वहन्तीति त्रयोदशेति ब्रूयात् सगद्ब्रूयात् कस्तानि नरभिमीतेति प्रजापतिरिति ब्रूयात् सगद्ब्रूयात् कुतस्तानि निरभिमीतेति आत्मन इति प्राणापानाभ्यामेव पाकश्वन्तर्यामो निरभिमीत व्यानादुपागुंषु सवनं वाच ऐन्द्रवाजवं दक्षक्रतुभ्यां मैत्रावरुणं श्रोत्रादाश्विनं चक्षुषः शुक्रामन्थिनौ आत्मन आग्रगणम् अङ्गेभ्य उक्थ्यम् आयुषोध्रुवं प्रतिष्ठागारुतुपात्रे यज्ञं वावतं प्रजापतिर्निरमिमीत स निर्मितो नाध्रिगतसमव्लीगत स गयतान् प्रजापतिरपि वापानपश्यत् तान्निरवपते तैर्वै स यज्ञमप्यवपते यदपि वापा भवन्ति यज्ञस्य धृत्या असंलयाय
ऋतमेव परमेष्ठी ऋतन्नात्येति किञ्चन ऋते समुद्र आहितः ऋते भूमिरिजग्श्रिता अग्निस्तिग्मेन शोचिषा तप आक्राहान्तमुष्णिः शिरस्तपस्याहितं वैश्वानरस्य तेजसा ऋतेनास्त्य निवर्तके सत्येन परिवर्तके तपसास्यानुवर्तके शिवेनास्योपवर्तके शग्मेनास्याभिवर्तके तदृतं तत्सत्यं तद्व्रतं तच्छकेगं तेन शकेगं तेन राध्यासं यद्घर्मः पर्यवर्तयत् अन्तान् पृथिव्या दिवः अग्निरीशान ओजसा वरुणोऽधीतिभिः सह इन्द्रो मरुद्भिः सखिभिः सह अग्निस्तिग्मेन शोचिषा तप आक्राहान्तमुष्णिः शिरस्तपस्याहितं वैश्वानरस्य तेजसा ऋतेनास्त्य निवर्तके सत्येन परिवर्तके तपसास्यानुवर्तके शिवेनास्योपवर्तके शग्मेनास्याभिवर्तके तदृतं तत्सत्यं तद्व्रतं तच्छकेगं तेन शकेगं तेन राध्यासं यो अस्याः पृथिव्यास्त्वचि निवर्तगत्योषधीः अग्निरीशान ओजसा वरुणोऽधीतिभिः सह इन्द्रो मरुद्भिः सखिभिः सह अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिः शिरस्तपस्याहितं वैश्वानरस्य तेजसा ऋतेनास्य निवर्तके सत्येन परिवर्तके तपसास्यानुवर्तके शिवेनास्योपवर्तके शग्मेनास्याभिवर्तके तदृतं तत्सत्यं तद्व्रतं तच्छकेगं तेन शकेगं तेन राध्यासं एकं मासमुदसृजत् परमेष्ठी प्रजाभ्यः तेनाभ्यो मह आवहत् अमृतं मर्त्याभ्यः प्रजामनुप्रजागसे तदुते मर्त्यामृतं येन मासा अर्धमासाः ऋतवः परिवत्सराः येन ते प्रजापते ईशानस्यन्यवर्तयन् तेनाहमस्य ब्रह्मणा निवर्तयामि जीवसे अग्निस्तिग्मेन शोचिषा तप आक्रान्तमुष्णिः शिरस्तपस्याहितं वैश्वानरस्य तेजसा ऋतेनास्त्य निवर्तके सत्येन परिवर्तके तपसास्यानुवर्तके शिवेनास्योपवर्तके शग्मेनास्याभिवर्तके तदृतं तत्सत्यं तद्व्रतं तच्छकेगं तेन शकेगं तेन राध्यासं देवा वैगद्यज्ञे कुर्वत तदसुरा अकुर्वत ते सुरा ऊर्ध्वं पृष्ठेभ्यो नापश्यन् ते केशानग्रे वपन्त अथ श्मश्रूणि अथोपपक्षौ ततस्ते वाञ्छ आयन् पराभवन् यस्यैवं वपन्ति अवाङेति अथोपरैव भवति अथ देवा ऊर्ध्वं पृष्ठेभ्यो पश्यन् त उपपक्षावग्रे वपन्त अथ श्मश्रूणि अथ केशान् ततस्ते भवन् सुवर्गं लोकमायन् यस्यैवं वपन्ति भवत्यात्मना अथ सुवर्गं लोकमेति अथैतन्मनुर्वप्त्रे मिथुनमपश्यते स श्मश्रूण्यग्रे वपत अथोपपक्षौ अथ केशान् ततो वै स प्राजागतप्रजगा पशुभिः यस्यैवं वपन्ति प्रजगा पशुभिर्मिथुनैर्जागते देवासुरास्तिञ्जत्ता आसन् ते संवत्सरे व्यागच्छन्त तान् देवाश्चातुर्मास्यैरेवाभिप्रागुञ्जत वैश्वदेवेन चतुरो मासो वृञ्जतेन्द्रराजानः तान् शीर्षन्निचावर्तयन्त परिच वरुणप्रकाशैश्चतुरो मासो वृञ्जत वरुणराजानः तान् शीर्षन्निचावर्तयन्त परिच साकमेधैश्चतुरो मासो वृञ्जत सोमराजानः तान् शीर्षन्निचावर्तयन्त परिच या संवत्सर उपजीवासीत् तामेषामवृञ्जत ततो देवा अभवन् परासुराः य एवं विद्वागश्चातुर्मास्यैर्गजते भ्रातृव्यश्चैव मासो वृत्वा शीर्षन्नि च वर्तकते परिच ईशा संवत्सर उपजीवा वृङ्क्ते तां भ्रातृव्यस्य क्षुधाश्च भ्रातृव्यः परा भवति
लोहितागसेन निवर्तयते यद्वा यमामग्निर्हृता वा गते निवर्तयति एतदेवैनागुं रूपं कृत्वा निवर्तयति सा ततश्वश्व भूयसे भवन्त्येति प्रजागते य एवं विद्वान् लोहितागसेन निवर्तयते एतदेव रूपं कृत्वा निवर्तयते स ततश्वश्व भूयान् भवन्नेति प्रैवजागते त्रेण्याशलल्या निवर्तयेत त्रीणि त्रीणि वै देवानामृद्धानि त्रीणि छन्दागुंसि त्रीणि सपठानि त्रिग इमे लोकाः ऋद्ध्यामेव तद्वीर्य एषु लोकेषु प्रतितिष्ठति यच्चातुर्मास्य याज्यात्मनो नावद्येत् देवेभ्य आवृश्चेत चतुर्षु मासेषु निवर्तयेत परोक्षमेव तद्देवेभ्य आत्मनो वद्यत्यनाः व्रस्काय देवानां वा एष आनीतः यश्चातुर्मास्य याजी य एवं विद्वान्नि च वर्तयते परिच देवता एवाप्येति नास्त्य रुद्रः प्रजां पशूनभिमन्यते आयुषः प्राणगुं सन्तनु प्राणादपानगुं सन्तनु अपानाद्व्यानगुं सन्तनु व्यानाच्चक्षुः सन्तनु चक्षुषश्रोत्रगुं सन्तनु श्रोत्रान्मनः सन्तनु मनसो वाचगुं सन्तनु वाच आत्मानगुं सन्तनु आत्मनः पृथिवीगुं सन्तनु पृथिव्या अन्तरिक्षगुं सन्तनु अन्तरिक्षाद्दिभगुं सन्तनु दिवस्तुभः सन्तनु इन्द्रो दधीचो अस्तभिः वृत्राण्यप्रतिष्कुतः जघाननवतीर्नव इच्छन्नश्वश्च गच्छिरः पर्वतेष्वपश्रितं तद्विदच्छर्यणावति अत्राहघोरमन्वत नामत्वष्टुरपीच्यम् इत्था चन्द्रमसो गृहे इन्द्रमिद्गाथिरो बृहत् इन्द्रमर्केभिरर्किणः इन्द्रं वाणीरनूषत इन्द्र इद्धर्योऽस्य च सम्मिश्ल आवचो युजा इन्द्रो वज्रीहिरण्ययः इन्द्रो दीर्घागचक्षसे आसूर्यगुं रोहयद्दिवि विगोभिरद्रिमैरगते इन्द्रवाजेषु नो अव सहस्रप्रथनेषु च उग्र उग्राभिरूतिभिः तमिन्द्रं वाजगामसि महे वृत्राय हन्तवे स वृषा वृषभो भुवत् इन्द्रः सदा मने कृतः ओजिष्ठः स बले हितः जुम्नेश्लोकी स सौम्यः गिरावज्रो न संभृतः सबधो अनपच्युतः पवक्षुरुग्रो अस्त्रितः देवासुरास्तिङ्गत्ता आसन् प्रजापतिरिन्द्रं ज्येष्ठं पुत्रमपन्यधत्त नेदेदमसुरा बलीयागुंसोहनन्निति प्रह्क्रादो हवैकायाधवः विरोचडग्रस्पं पुत्रमपन्यधत्त नेदेनं देवा अहनन्निति ते देवाः प्रजापतिमुपसमेत्योषुः नाराजकश्च युद्धमस्ति इन्द्रमन्विच्छामेति तैयज्ञक्रतुभिरन्वैच्छन् तैयज्ञक्रतुभिर्नान्वविन्दन् तमिष्टिभिरन्वैच्छन् तमिष्टिभिरन्वविन्दन् तदिष्टीडामिष्टित्वम् येष्टयो हवै नाम ता इष्टय इत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तस्मा एतमाज्ञा वैष्णवमेकादशकपालं दीक्षणीयन्निरवपन् तदपद्रुत्या तन्वता तान् पत्नी सिंह्याजान्त उपानयन् ते तदन्तमेव कृत्वा तद्रवन् ते प्रागणीकमभिसमारोहन् तदपद्रुत्या तन्वता तान् छैवन्त उपानयन् ते तदन्तमेव कृत्वा तद्रवन् त आतिथ्यमभिसमारोहन् तदपद्रुत्या तन्वता तानिडाहान्त उपानयन् ते तदन्तमेव कृत्वा तद्रवन् तस्मादेता एतदन्ता इष्टगः सन्तिष्ठन्ते एवं हि देवा अकुर्वत इति देवा अकुर्वत इत्युवै मनुष्याः कुर्वते ते देवा ऊचुः यद्वा इदमुच्चैर्यज्ञेन च राम तन्नो सुधाः पाप्मानुविन्दन्ति उपागुंशूपसदा च राम तथा नो सुधाः पाप्नानानुवेत्स्यन्तीति त उपागुंशूपसदमतन्वत तिस्र एव सा विधेनीरनूच्य स्रुवेणाघारपाघार्य तिस्रः पराचीराहुतीरुहुत्वा स्रुवेणोपसदञ्जुहवाञ्चक्रुः
उग्रं वचो अपावधीं त्वेषं वचो अपावधीगस्वाहेति अशनया पिपासे हवा उग्रं वचः येनश्च वैरहत्यं च त्वेषं वचः एतगुं हवावतच्चतुर्धा विहितं पाप्मानं देवा अपजघ्निरे तथो एवैतदेवं विद्यजमानः तिस्र एव साभिधेनीरनूच्य स्रुवेणाघारपाघार्य तिस्रः पराचीराहुतीरुहुत्वा स्रुवेणोपसदन् जुहोति उग्रं वचो अपावधीं त्वेषं वचो अपावधीगस्वाहेति अशनया पिपासे हवा उग्रं वचः येनश्च वैरहत्यं च त्वेषं वचः एतमेव तच्चतुर्धा विहितं पाप्मानं गजभानोपहते तेऽभिनीयैवाहः पशुपालभन्त अह्न एव तद्देवा अवर्तिं पाप्मानं मृत्युमपजघ्निरे तेनाभिनीगेव रात्रेः प्राचरन् रात्र्या एव तद्देवा अवर्तिं पाप्मानं मृत्युमपजघ्निरे तस्मादभिनीयैवाहः पशुपालभेताम् अह्न एव तद्यजमानो वर्तिं पाप्मानं भ्रातृव्यानपनुदते तेनाभिनीगेव रात्रेः प्रचरेत् रात्र्या एव तद्यजमानो वर्तिं पाप्मानं भ्रातृव्यानपनुदते स एष उपवसति येऽहन्विदेवत्यः पशुरालभ्यते द्वयं वा अस्मिन् लोके गजमानः अस्ति च भागुंसं च अस्ति चैव तेन भागुंसं च गजमानः सद्गुस्कुरुते तावा एताः पञ्चदेवताः अग्निशोमावग्निर्मित्रा वरुणौ पञ्चपञ्चे वै यजमानः त्वं मागुंसग्गस्तावास्थिमज्जा एतमेव तत्पञ्चधा विहितमात्मानं वरुणपाशान्मुञ्चति भेषजताकी निर्वरुणत्वाय तगुं सप्तभिश्छन्दोभिः प्रातरह्वयन् तस्मात् सप्तचतुरुत्तरादिछन्दागुंसि प्रातरनुवाकेनोच्यन्ते तमेते गोपसमेत्योपासीदन् उपास्मै गायतानरयिति तस्मादेतगा बहिष्पवपाद उपसद्यः स समुद्र उत्तरतः प्राज्वलद्भूम्यन्तेन एष वावस समुद्रः यच्चात्वालः एष उवेव स भूम्यन्तः यद्वेद्यन्तः तदेतत्त्रिशलं त्रिपूरुषं तस्मात्तन्त्रिवितस्तं खनन्ति सुवर्णरजताभ्यां कुशीभ्यां परिगृहीत आसीत् तं यदस्या अध्यजनयन् तस्मादादित्यः अथ गत्सुवर्णरजताभ्यां कुशीभ्यां परिगृहीत आसीत् सास्य कौशिकता तन्त्रिवृताभिप्रास्तुवता तन्त्रिवृता ददता तन्त्रिवृता हरन् यावती त्रिवृतो मात्रा तं पञ्चदशेनाभिप्रास्तुवता तं पञ्चदशेना ददता तं पञ्चदशेनाहरन् यावती पञ्चदशस्य मात्रा तगुं सप्तदशेनाभिप्रास्तुवता तगुं सप्तदशेना ददता तगुं सप्तदशेनाहरन् यावती सप्तदशस्य मात्रा तस्य सप्तदशेन ह्रियमाणस्य तेजोहरोपतते तमेकविगुंशेनाभिप्रास्तुवता तमेकविगुंशेना ददता तमेकविगुंशेनाहरन् यावत्येकविगुंशस्य मात्रा ते यत्त्रिवृतास्तुवते त्रिवृतैव तद्यजपादपाददते तन्त्रिवृतैव हरन्ति यावती त्रिवृतो मात्रा अग्निर्वै त्रिवृत् यावद्वा अग्नेर्दहतो धूम उदेत्यानुव्येति तावती त्रिवृतो मात्रा अग्नेरेवैनं तत् मात्रागुंसागुज्यगुंसलोकताङ्गमगन्ति अथ यत्पञ्चदशेन स्तुवते पञ्चदशेनैव तद्यजपादपाददते तं पञ्चदशेनैव हरन्ति यावती पञ्चदशस्य मात्रा चन्द्रमा वै पञ्चदशः एष हि पञ्चदश्यावपक्षीयते पञ्चदश्यावापूर्यते चन्द्रमस एवैनं तत् मात्रागुंसागुज्यगुंसलोकताङ्गमगन्ति अथ यत्सप्तदशेन स्तुवते सप्तदशेनैव तद्यजमानमाददते तगुं सप्तदशेनैव हरन्ति यावती सप्तदशस्य मात्रा प्रजापतिर्वै सप्तदशः प्रजापतेरेवैनं तत्
मात्रा गुंसागुज्यगुंसलोकताङ्गमयन्ति अथ गदेकविगुंशेन स्तुवते एकविगुंशेनैव तद्यजमानमादधते तमेकविगुंशेनैव हरन्ति यावत्येकविगुंशस्य मात्रा असौ वा आदित्य एकविगुंशः आदित्यस्यैवैनं तत् मात्रा गुंसागुज्यगुंसलोकताङ्गमयन्ति ते कुश्यौ व्यघ्नन् ते अहोरात्रे अभवताम् अहरेप सुपर्णाभवत् रजता रात्रिः स गदादित्य उदेति एतामेव तत्सुपर्णाङ्कुशीमनुसमेति अथ गदस्तमेति एतामेव तद्रजताङ्कुशीमनुसंविशति प्रह्रातो हवैकायाधवः विरोचनग्रस्पम् पुत्रमुदास्यत् सप्रदरो भवत् तस्मात् प्रदरादुदकन्नाचामेत् ये वै चत्वारस्तोमाः कृतं तत् अथ ये पञ्च कलिः सः तस्माच्चतुष्टोमः तच्चतुष्टोमस्य चतुष्टोमत्वं तदाहुः कतमादितादिज्योतिगुंषि य एतस्य स्तोमा इति त्रिवृत्पञ्चदशः सप्तदश एकविगुंशः एतानि वावतादिज्योतिगुंषि य एतस्य स्तोमाः सोऽब्रवीत् सप्तदशेन क्रियमाणो व्यलेशिषि भिषज्यतमेति तमश्विनौ धानाभिरभिषज्यताम् पूषाकरम्भेण भारती परिवापेन मित्रावरुणोपयस्य या तदाहुः यदश्विभ्याम् धानाः पूष्णः करम्भः भारत्यै परिवापः मित्रावरुणयोः पयस्याथ कस्मादेतेषाकुं हविषामिन्द्रमेव गजन्तीति एताः केनम् देवतागिति ब्रूयात् एतैर्हविर्भिरभिषज्यग्रस्तस्मादिति तं वसवोष्टाकपालेन प्रातः सवनेऽभिषज्यन् रुद्रा एकादशकपालेन पाथ्यन्दिने सवने विश्वे देवा द्वादशकपालेन तृतीयसवने सगदष्टाकपालान् प्रातः सवने कुर्यात् एकादशकपालान् माध्यन्दिने सवने द्वादशकपालागस्तृतीयसवने विलोभतज्यज्ञस्य क्रियेत एकादशकपालानेव प्रातः सवने कुर्यात् एकादशकपालान् माध्यन्दिने सवने एकादशकपालागस्तृतीयसवने यज्ञस्य सलोमत्वाय तदाहुः यद्वसूनां प्रातः सवनं रुद्राणां माध्यन्दिनगुं सवनं विश्वेषां देवानां तृतीयसवनम् अथ कस्मादेतेषाकुं हविषामिन्द्रमेव गजन्तीति एताः केनं देवतागिति ब्रूयात् एतैर्हविर्भिरभिषज्यग्रस्तस्मादिति तस्या वाचोपपादादभिभयोः तमेतेषु सप्तसु छन्दस्वश्रयन् यदश्रयन् तच्छ्रायन्ति यस्य श्रायन्ति गत्वं यदवारयन् तद्वारवन्ति यस्य वारवन्ति गत्वं तस्या वाच एवावपादादभिभयुः तस्मा एतानि सप्तचतुरुत्तराणि छन्दागस्त्युपादधुः तेषामथि त्रीण्यरिच्छन्त न त्रीण्युदभवन् स बृहतीमेवास्पृशत् द्वाभ्यामक्षराभ्याम् अहोरात्राभ्यामेव तदाहुः कतमासा देवाक्षरा बृहती यस्यां तत्प्रत्यतिष्ठत् द्वादशपौर्णमास्यः द्वादशाष्टकाः द्वादशामावास्याः एषा वावसा देवाक्षरा बृहती यस्यां तत्प्रत्यतिष्ठतिति यानि च छन्दागश्चत्यरिच्छन्त यानि च नोदभवन् तानि निर्वीर्याणि हीनान्यमन्यन्त सा ब्रवीद्बृहती मामेव भूत्वा मामुपसगृष्टगतेति चतुर्भिरक्षरैरनुष्टुग्बृहतीन्नोदभवत् चतुर्भिरक्षरैः पङ्क्तिर्बृहतीमत्यरिच्यत तस्यामेतानि चत्वार्यक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम् अष्टाभिरक्षरैरुष्टिग्बृहतीन्नोदभवत् अष्टाभिरक्षरैस्तृष्टुग्बृहतीमत्यरिच्यत तस्यामेतान्यष्टावक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम्
द्वादशभिरक्षरैर्गायत्री बृहतीन्नोदभवत् द्वादशभिरक्षरैर्जगति बृहतीमत्यरिज्यत तस्यामेतानि द्वादशाक्षराण्यपच्छिद्या दधात् ते बृहती एव भूत्वा बृहतीमुपसमश्रयताम् सोऽब्रवीत् प्रजापतिः छन्दागुंसि रथो मे भवता युष्माभिरहमेतमध्वानमनुसञ्चराणीति तस्य गायत्री च जगती च पक्षावभवता उष्णिक्ष्य त्रिष्टुप् च प्रष्ट्यौ अनुष्टुप् च पङ्क्तिश्चतुर्यौ बृहत्येवोद्धिरभवत् स गेतं छन्दो रथभास्थाय एतमध्वानमनुसमचरते एतगुं हवै छन्दो रथभास्थाय एतमध्वानमनुसञ्चरति तेनैष एतत्सञ्चरति य एवं विद्वान् सोमेन गजते यवुचैनमेवं वेद हरिः ओम् प्रथमाष्टके पञ्चमः प्रश्नः समाप्तः।